तथामारुजन्तो हर्षामाणासदृषितामारुत्वः तिग्मेषाभायुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरेवमन्योत्पिषितस्ताहस्वसेनानिर्नस्सहुरेहूत एधि हत्वा यशत्रून् विभाजस्ववेद ओजो विमानो विमृधो नुदस्व सहस्वमन्योऽभिमातिमस्मे रुजन् मृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्थे पाजो नन्वारो रुद्रे वशी वशन् नयस एकजत्वम् एको बहूनामासि मन्यवीळितो विषम् विषंयुधये संशेषाधि अकृत्तरुत्वया युजा वयन्द्युमन्तम् घोषम् विजयाया कृण्महे विजेशकृतीन्द्र इवानवब्रवो अस्माकम् मन्यो अधिपाभावे प्रियन्ते नामा सहुरे गृणीमसि विद्मातमुत्संयता बभूथ नाभूत्या सहजा वज्रसायकसः बिभर्षभिभूत उत्तारम् कृत्वा नो मन्यो सहमेद्येधि महाधनस्य पुरुहूत संसृजि सन्दृष्टन्धनामुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः भियम् दधानाहृदायेषु शत्रावः पराजितासो अपनिलायन्ताम् धन्वानागाधन्वाना जिञ्जायेम धन्वाना तीव्राः समदो जयेम धनुःशत्रोरपकामम् कृणोति धन्वाना सर्वाः प्रदिशो जयेम शतमानम् भवति शतायः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिय प्रतिष्ठति हरिः ओ
Now